अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगविद्यमाः। श्रीभगवान् उवाच मय्यावेश्य मनो ये माम् इच्छायुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। एत्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमसिंचं च कूटस्थमचलं ध्रुवं संनियं नेन्द्रियग्रामं सर्वत्र समुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मुच्यसंसारसागरात् भवामि न चिरात्मार्ता। मय्यावेशितचेतसां मय्येवामनादत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अतोऽध्वं न संशयः। अथ चित्तं समादोतुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोषि मत्कर्मा परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अतैतदभ्यशक्तोषि कर्तुं मज्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद्ज्ञानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागच्चातीरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च यन्ममो निरहङ्कारः समदुःखसुखः क्षमे सन्तुष्टः सततं योगी यतात्मदृढनिश्चयः मय्यर्पिता मनोबुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः। अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानवमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिः भक्तिमान् मे प्रियो नरः। ये तु धन्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदाना मत्परमां तीव मे भक्तास्ते तीव मे प्रियाः।